श्रीनारायण हृदयस्तोत्रम्। अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता। ॐ बीजं नमः शक्तिः नारायणायेति कीलकं श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः करन्यासः। ॐ नारायणः परं ज्योतिरिति अङ्गुष्ठाभ्यां नमः। नारायणः परं ब्रह्मेति तर्जनीभ्यां नमः। नारायणः परो देव इति मध्यमाभ्यां नमः। नारायणः परं धामेति अनामिकाभ्यां नमः। नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। नारायणः परं ज्योतिरिति हृदयाय नमः। नारायणः परं ब्रह्मेति शिरसे स्वाहा। नारायणः परो देव इति शिखायै वौषट्। नारायणः परं धामेति कवचाय हुं। नारायणः परो धर्म इति नेत्रभ्याम् औषट्। विश्वं नारायण इति अस्राय फट् दिग्बन्धः। ॐ ऐन्द्रद्यादिदशदिशं ॐ नमः सुदर्शनाय सहस्रारायं हुं फट् हुं बध्नामि नामश्चकाय स्वाहा इति प्रतिदिशं योज्यम्। अथ ध्यानम्। उद्यादादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिं। त्रैलोक्याधारचक्रं तदुपरि कमटं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुश शिखरदलं कर्णिकाभूतमेरुं तत्रस्थं शान्तिमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि। अथ मूलाष्टकम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण द्विदिद् जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविनारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्याः स्याद्गुरु नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। अथ प्रार्थनादशकं। नारायण त्वमेवासि दहराङ्के ह्यधिस्थितः प्रेरकः प्रेर्यमानानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवत्कृद्भावबोधकः भावार्थकृद् भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्त्रातास्ति त्वदन्यत्र हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् संसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा विभो। पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगन्त्रये त्वयाहं नैव सृष्टश्चैन्न सा तव दयालुता आमयो वा न सृष्टश्चे दौषधस्य वृतोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोत्र पापेभ्यस्त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयं स्तोत्रं यदि चेत् तद्विनाकृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः कुर्यन्ति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं
जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयां नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपे नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं सर्वान् कामान् आप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः यत्र एतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाचवेतालभयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुवारे च दात्रौ च पूजयेत् पुस्तकद्वयं सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यर्थवरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम्।